11 मुखी हनुमान जी का यह अदृश्य 11वां मुख शत्रु संहारक मंत्र बजाते ही आपका शत्रु अदृश्य हो जाएगा। अगर कोई दुष्ट शत्रु आपके जीवन में बार बार लौटकर आता है और आपको नुकसान पहुंचाता है तो इसका अर्थ है कि आपने उसे जड़ से नहीं उखाड़ा है। भक्तों, हनुमान जी के इस महाशक्ति मंत्र के माध्यम से आज हम उस अदृश्य 11वें मुख का आवाहन करने जा रहे हैं जो आपके दुष्ट शत्रुओं को सिर्फ संहार ही नहीं करेंगे बल्कि उसके अस्तित्व को ही मिटा देंगे। भक्तों, शत्रु के अदृश्य होने का अर्थ है कि उसका नाम, उसकी चाल, उसका अस्तित्व विलोपम कुरु कुरु यानी विलुप्त हो जाएगा और आपको ऐसा महसूस होगा कि जैसे वह शत्रु कभी था ही नहीं। यह महाशक्ति मंत्र हनुमान जी के प्रचंड मुख से आज्ञा लेता है जो शत्रु के प्रचंड बुद्धि में, प्रचंड गति में यानी उसकी छिपी हुई चालों को लक्ष्य करके उसका वध कर देता है। अगर आप अपने ऊपर से सभी प्रकार के शत्रु बाधा और भूत प्रेत की साया को तुरंत दूर करना चाहते हैं तो आप भयमुक्त होकर 11 मुखी हनुमान जी का ध्यान करके इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने। हनुमान जी आपके ऊपर से शत्रु बाधा खत्म करते हुए आपकी सभी मनोकामनाओं की पूर्ति अभी से करना प्रारंभ कर देंगे। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ओम ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन सर्व अस्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् परकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तंभय स्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः स्तम्भय स्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तंत्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तंभय अस्तंभय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। ॐ ह्रीं हं स्फ्रौं प्रच्छन्न मुखधारिणे महाशक्ति वीराय एकादश वक्त्राय अदृश्य काल रूपिणे सर्वशत्रुन् सर्वास्तित्वं नाशं कुरु कुरु विलोपं कुरु कुरु भूत प्रेत ग्रहान् प्रकृत तन्त्रान् छेदनं कुरु कुरु शत्रु बुद्धिं शत्रु गतिं शत्रु मनोरथान् उच्चाटनं कुरु कुरु प्रच्छन्न बुद्धिं प्रच्छन्न गतिं सर्वतः अस्तम्भय अस्तम्भय मम कार्यं साधय साधय मम रक्षार्थं प्रकटे कुरु कुरु स्वाहा। अगर आप जीवन भर सभी प्रकार के शत्रु बाधा से मुक्त रहना चाहते हैं तो आप सही कर्म करते रहें और 11 से 108 दिन तक नित्य दिन एक बार जब भी समय मिले इस मंत्र पाठ को बजाकर पूरा सुने। वीडियो को लाइक शेयर करें, चैनल को सब्सक्राइब करें और इस दरबार की घंटी को अपने जीवन में एक बार जरूर बजाएं। भक्तों, धैर्य के साथ हनुमान जी पर भरोसा रखें, आपका जीवन हमेशा शत्रु बाधा से मुक्त रहेगा।